संजाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं प्रेदयन्ति आपो न शोषयति मारुतः कम्पितुमर्हसि धर्म्याधियोद्धात् श्रेयोन्यत् क्षत्रियस्य न विद्यते अतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीं तस्मात् व्यामिश्रणेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वदनीश्चित्य येन श्रेयो अहम् आप्नुयाम्। सक्तः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्वाद् विद्वांस्तथा सक्तः स्थिकेर्षुर्लोकसङ्ग्रहम् मयि सर्वाणि कर्माणि ध्यात्मचेतसा निराशी निर्ममो भूत्वा युध्यस्व विगतज्वरः अथ केन प्रयुक्तोऽयम् आपं चरति पुरुषः अनिच्छन्नपि वार्ष्णेय
बड़ा दिव नियोजितः। काम एष क्रोध एष रजो गुण समुद्भवः महाशनो पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम्। अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयम् त्वमादौ प्रोक्तवान्निति। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय संभवामि युगे युगे संभवामि युगे युगे। मदनुग्रहाय परमं गुह्य मध्यात्मसङ्गीतं योक्तो योक्तं वचस्तेन मोहयोयं विगतो मम एवं एतत् तथार्थ आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपं ऐश्वरं पुरुषोत्तमा ऐश्वरं द्रष्टुमनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योग ऐश्वरम्।
यथा नदीनां बहवो वेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा इशन्ति वक्त्राणि अभिविज्वलन्ति आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञानमिच्छामि भवन्तमाद्यं न हि प्रजानामि तव प्रवृत्तिम् भव सभ्य साचिन